नमस्काराः सुहृदः। सिद्धान्तकौमुद्याः तिङन्तप्रकरणान्तर्गते आदादिप्रकरणपाठे अद्य 28-द्विशततमः पाठः प्रारभ्यते। विगते पाठे दिह उपचये इति धातोः किंच लिह आस्वादने इति धातोः द्वयोरपि धातवोः सर्वेषु लकारेषु रूपाणि यथास्थानं तत्र तत्र प्रक्रियाविशेषनिर्देशपूर्वकं निगदितानि। ततः अग्रे अद्य रूपाणि वक्तव्यानि। चत्वारः धातवः स्वरितेतः ये उक्ताः तेषां तु रूपाणि निगदितानि। अग्रे अस्ति चक्षिङ् व्यक्तायां वाचि। चक्षिङ् धातुः वर्तते स्पष्ट वाण्यां, विशेषतः व्याख्याने निगूढार्थस्य वाक्यस्य शास्त्रस्य वा स्पष्ट रहस्यार्थप्रतिपादने भावार्थप्रतिपादने अयं धातुः प्रयुज्यते। व्याख्या अस्मादेव धातोः विपूर्वकात् आङ्पूर्वकाच्च व्याख्या इति शब्दः। चक्षिणः स्थाने ख्यायादेशो भवति। चक्षिणः ख्याय इति सूत्रेण आर्धातुकेषु प्रत्ययेषु अतएव व्याख्यानम् इत्यत्रापि अयं धातुः, व्याख्या इत्यत्रापि अयं धातुः। परस्मैपदेषु आत्मनेपदेषु च आर्धातुकेषु लकारेषु च आर्धातुकसंज्ञकेषु कृत्सु च चक्षिणः ख्याय इति अग्रे उच्यमानेन सूत्रेण धातोः स्थाने ख्यायादेशो भवति। तत्र वार्तिककारेण क्षायादेशः कथितः, सोऽपि व्याख्यास्यते। अयं दर्शनेपि स्पष्टवाण्याम् अपि व्याख्याने अर्थे अपि सहैव दर्शने अर्थे अपि अयं धातुः वर्तते। धातूनाम् अनेकार्थत्वात् अनेकार्थाः धातवो भवन्ति इति उक्तं पौनः पुन्येन। इकारोनुदात्तो युजर्थः। चक्षिङ् इत्यत्र इकारः नकारात् प्राग्वर्ती इकारः अनुदात्तः अस्ति। इत्संज्ञकः उपदेशे जन्मनासिक इत् इत्यनेन इकारस्य इत्संज्ञा भवति। स च इकारः अनुदात्तः अस्ति। अनुदात्तस्य इकारस्य इत्संज्ञायां सत्याम् अयं धातुः अनुदात्तेत् भवति। तत्र प्रश्नो भवेत्, अस्य धातोः अनुदात्तेत्वं किमर्थम्? आत्मनेपदार्थं भवति, अनुदात्तेत्वात् आत्मनेपदं भवति, परन्तु अयं धातुस्तु ङित् वर्तते। ङित्वादेव आत्मनेपदं सिद्धं। पुनः अनुदात्तस्य इकारस्य इत्संज्ञकस्य ग्रहणम् उच्चारणम् अत्र धातौ उपदेशे किमर्थं कृतम् इति प्रश्नः मनसि आयाति। तस्य प्रश्नस्य समाधानं कृतम् आचार्येण। इकारः अनुदात्तो युजर्थः। युजर्थः युच् प्रत्ययार्थः भावे
ल्युटं बाधित्वा अन्येषु कारकेषु च ल्युट् प्रत्ययं बाधित्वा युच् प्रत्यय विधानार्थम अस्य धातोः अनुदात्तत्वम् अपेक्षितं वर्तते। तदर्थम अनुदात्तः इकारः इत्संज्ञकतया अत्र उच्चारितः। तस्य फलं किम् उच्यते विचक्षणः प्रथयन्। विचक्षणः इत्यत्र वि उपसर्गपूर्वकः अयमेव चक्ष धातुः वर्तते। अस्मात् चक्ष धातोः ल्युट् प्रत्ययः प्राप्तः ल्युट् च इति सूत्रेण। तं ल्युटं बाधित्वा युच् प्रत्यय युच् प्रत्ययो विधीयते। केन सूत्रेण? अनुदात्तेतश्च हलादेः इति सूत्रेण। चक्ष धातुः हलादेः अस्ति, किंच अनुदात्तेत वर्तते। अतः अनुदात्तेत्वात् अस्मात् धातोः ल्युटं बाधित्वा युच् प्रत्ययो भवति, रूपं सिद्ध्यति विचक्षणः। किं ल्युटि प्रत्यये विचक्षणः इति न सिद्ध्येत्? रूप सिद्धिस्तु ल्युटि प्रत्यये अपि भवितुम् अर्हति। ल्युटि अपि अनुबन्धलोपे यु इति अवशिष्यते, युचि अपि अनुबन्धलोपे यु इति अवशिष्यते। यु इत्यस्य स्थाने अनादेशो भवति युवोरनाको। तदेव रूपं ल्युटि प्रत्यये, तदेव च रूपं युचि प्रत्यये सिद्ध्यति। अतः किमर्थं ल्युटं बाधित्वा युच् प्रत्यय विधानार्थम अस्य धातोः अनुदात्तेत्वं कृतम् इति प्रश्नः उपस्थितः एव भवति। तत्र किं वक्तव्यं? ल्युट् प्रत्ययः लित् भवति, लित्व प्रयुक्तः स्वरो भवति लिति इति सूत्रेण। लिति प्रत्यये परतः पूर्वम् उदात्तं भवति, लिति इति सूत्रेण। यदि ल्युट् प्रत्ययः स्यात् तदा लिति इति सूत्रेण लित् यः प्रत्ययः तस्मात् पूर्ववर्ती यः अच सः उदात्तो भविष्यति। स नेष्टः। अतः ल्युटं बाधित्वा अत्र युच् प्रत्ययः कृतः अनुदात्तेत्वात्। युच् प्रत्ययः लित् नास्ति, अतः लिति इति स्वरो न प्रवर्तते, किन्तु युच् प्रत्ययः चित् वर्तते। अतः चितः इति सूत्रेण अन्तः उदात्तो भवति। चितः सप्रकृतेर् बहुवकजर्थम् इति तत्र वार्तिकम् अपि वर्तते। चितः प्रकृतिसहितस्य, यतोहि बहुच् प्रत्ययः चित् अस्ति, सः अन्तो न भवति। कुत्र भवति बहुच् प्रत्ययः? बहुच् प्रत्ययः कुत्र भवति? आदिः भवति। बहुपटवः बहुच् प्रत्ययः प्रकृतेः आदिः भवति। अकच् प्रत्ययः अपि अन्तो न भवति। कुत्र भवति? प्राक् टेः अव्यय सर्वनाम्नाम् अकच् प्राक् टेः, टेः प्राक् भवति। अतः सप्रकृतेः इत्युक्तं। प्रकृति सहितः यः चित् प्रत्ययः तस्य समुदायस्य यः अन्तः सः उदात्तः भवति। अत्र तु चित् प्रत्ययः अन्तः एव वर्तते। अन्तस्य उदात्त स्वरसिद्ध्यर्थं ल्युटं बाधित्वा युच् प्रत्यय विधानम् आवश्यकं। तदर्थम् अयं धातुः अनुदात्तेत् कृतः अस्ति। अवगतम्? विचक्षणः प्रथयन् नुं तु न। तदा प्रश्नो भविष्यति, यदि धातौ
इकारः अनुदात्तः इत अस्ति तर्हि अयं धातुः इदित् संजातः। इदित्वात् नुमागमापत्तिः स्यात्। इदितो नुम धातोः, ये धातवः इदितो भवन्ति तेभ्यः धातुभ्यः नुमागमो भवति। इदि धातोः नुम भवति न, इन्दति। विधि धातोः बिन्दति। इदित्वात् धातोः नुम भवति। यदि अयं धातुः इदित अस्ति, अनुदात्तस्य इकारस्य इत् संज्ञा वर्तते, तर्हि अयं धातुः इदित् संजातः। इदित्वात् नुमागमापत्तिः स्यात्। अत्र तु नुम नेष्टः, तर्हि किं करिष्यते? तत्र उक्तं नुम तु न, नुमागमापत्तिस्तु न विधातव्या। कस्मान्न विधातव्या? अन्ते इदितः इति व्याख्यानात्। इदितो नुम धातोः इति सूत्रस्य व्याख्यानावसरे व्याख्यातं यत् अत्र सूत्रे गोः पादान्ते इति सूत्रात् अन्ते इति पदम् अनुवर्तनीयं भवति। अतः अन्ते यः इत् इकारः, सः इकारः इत् संज्ञकः यस्य धातोः तस्य अन्ते दितो धातोः नुम् भवति। यस्य धातोः अन्तिमः इकारः इत् संज्ञकः तस्मादेव धातोः नुम् भवति। यथा इदि धाते इदि ऐश्वर्ये इदित् वर्तते, स इकारः अन्तः वर्तते, अतः अन्ते दित्वात् नुम् भवति, निन्दति इति रूपं सिद्ध्यति। अत्र तु इकारः अन्तः नास्ति। अत्र कः अन्तः अस्ति? ङकारः। इकारस्तु ङकारात् प्रागवर्ती वर्णो वर्तते। अतः अन्ते दित्वा भावात् अत्र नुमागमापत्तिः न करणीया। नुम् नास्ति। अन्ते इदितः इति व्याख्यानात्। तर्हि पुनः अयं प्रश्नो जागर्ति यत् यदि इकारः अनुदात्तः इत्संज्ञकः वर्तते तदा अयं धातुः अनुदात्तेत् भवति। अनुदात्तेतश्च धातोः आत्मनेपदं भवति। अनुदात्तङित आत्मनेपदं। यथा ङितः धातोः आत्मनेपदं भवति तथैव अनुदात्तेतः धातोरपि आत्मनेपदं भवति। तो अन्यतरेणैव सिद्धं। धातुः ङित् वा कर्तव्यः, अनुदात्तेत् वा कर्तव्यः। उभयम् अपि किमर्थं कृतम्? अनुदात्तेत् अपि कृतः, ङित् अपि कृतः। इदानीं ङित्वस्य किं फलम्? आत्मनेपदं तु अनुदात्तेत्वात् एव सिद्धम्। अनुदात्तेत्वं च आवश्यकं। कुतः? ल्युटं बाधित्वा युच् प्रत्यय विधानार्थम् इति पूर्वम् उक्तमेव। अतः चक्षि इत्येव धातुः पठ्यताम्। चक्षिङ् इति पाठः किमर्थः? नकारोच्चारणं किमर्थम्? तत्रापि समाधीयते नकारस्तु अनुदात्तत्व प्रयुक्तम् आत्मनेपदम् अनित्यम् इति ज्ञापनार्थः। पूर्वम् अपि इयं परिभाषा यथास्थानम् उक्ता। चक्षिङ् अस्मिन् धातौ एव नकारस्य अनुबन्धस्य आसञ्जनात् नकारानुबन्धकरणात् इयं परिभाषा ज्ञापिता भवति। यतो हि अनुदात्तेत्वैनैव आत्मनेपदं सिद्धं, नकारानुबन्धकरणं व्यर्थं। परन्तु अस्मिन् शास्त्रे किमपि व्यर्थं नास्ति। अतः व्यर्थम् इति प्रतीयमानेन
नकारेण इत्संज्ञकेन ज्ञाप्यते। किं ज्ञाप्यते? अनुदात्तत्वप्रयुक्तम् आत्मनेपदम् अनित्यं भवति। क्वचित् अनुदात्तत्वनिमित्तकम् आत्मनेपदं नापि प्रवर्तते। प्रायशः भवत्येव, परन्तु क्वचित् नापि भवति इति अनेन ज्ञाप्यते। नित्यप्रयुक्तम् आत्मनेपदं तु नित्यम् एव भवति। तो नित्यम् आत्मनेपद विधानार्थम् अयं धातुः नित्यम् एव आत्मनेपदी यथा स्यात् तथा व्याख्यातुम् अस्य धातोः ङित्करणम् अपि कृतम्। अस्याः परिभाषायाः ज्ञापनार्थम् अनुदात्तत्वप्रयुक्तम् आत्मनेपदम् अनित्यम् इति ज्ञापनार्थः ङकारः, इत्संज्ञकः ङकारः। तेन अस्य ज्ञापनस्य फलं किं? फलमपि उच्यते। स्फायन् निर्मोकसन्धि इत्यादि सिद्ध्यति। स्फायन् इति रूपं सिद्ध्यति। स्फायी वृद्धौ, स्फायी इत्यत्र ईकारः अनुदात्तः इति वर्तते। अयं धातुः अनुदात्तेत अस्ति। अनुदात्तेतः धातोः आत्मनेपदं भवति। अतः स्फाय धातोः लटि लकारे लटः स्थाने आत्मनेपदे लटः शत्रिशानचा वप्रथमा समानाधिकरणे इति सूत्रेण आत्मनेपद संज्ञकेन शानचा भाव्यम्। शानचः आत्मनेपद संज्ञा अस्ति। शता तु परस्मैपद संज्ञकः वर्तते। किन्तु अत्र स्फायन् इति प्रयोगे लटः स्थाने शानच् न कृतः, अपितु क्षत्रि इति आदेशः कृतः। क्षत्रि इति आदेशः परस्मैपदिनः धातोर्भवति। अयं धातुः परस्मैपदी तु नास्ति, अनुदात्तेत्वात् आत्मनेपदी वर्तते। तथापि अत्र आत्मनेपद संज्ञकस्य शानचः विधानस्य स्थाने परस्मैपद संज्ञकस्य शतुः विधानं कृतम्। कथं कृतम्? अनुदात्तत्व प्रयुक्तस्य आत्मनेपदस्य अनित्यत्वात्। अत्र आत्मनेपदं कथं प्राप्तम्? अनुदात्तत्वात्, परन्तु तत्तु अनित्यं वर्तते। अनित्यत्वात् कुत्रचित् प्रवृत्तिः नापि भवति। अतः अत्र अप्रवृत्त्या परस्मैपदसंज्ञकः शता एव आदेशः जातः। क्षत्रिप्रत्यये आदेशे कृते स्फायत् इति प्रातिपदिकात् प्रथमैकवचने सौ स्फायन् इति रूपं सिद्ध्यति। फलम् अपि उक्तम्। इदानीं धातोः अस्य लटि लकारे रूपाणि वक्तव्यानि। चक्ष धातोः लटि लकारे ङित्वात् आत्मनेपदे प्रथम पुरुषैकवचने तादेशे चक्षत कर्तरि शप् इति शपि शपः आदिप्रभृतिभ्यः शपः इति लुकि। चक्षत इत्यत्र त प्रत्यये अकारस्य टेः एत्वे एकारादेशे चक्षते। चक्ष इत्यत्र क्ष इति वर्णे कषयोः संयोगः वर्तते। तस्य संयोगस्य आदिः कः? ककारः। झल् तकारः परः वर्तते। तकारे झलि परे संयोगादेः ककारस्य स्कोः संयोगाद्योरन्ते च इति सूत्रेण लोपो भवति। तकारलोपे किम् अवशिष्टं? चष ते। षकारयोगे तकारस्य ष्टुत्वं टकारः रूपं सिद्धं चष्टे। द्विवचने आतामि टेः एत्वे चक्षाते। बहुवचने झ प्रत्यये झस्य आत्मनेपदेष्वन्तः इति अदादेशे टेः एत्वे चक्षते।
मध्यम पुरुषैक वचने थासि थासः से इति सूत्रेण थासः स्थाने से इति आदेशे चक्ष से सपि शपोलुकी चक्ष से इत्यत्र संयोगादेः ककारस्य संयोगादिलोपे किम् अवशिष्टं चष से षकारस्य षढोः कः सि दन्त्य सकारे परे मूर्धन्य षकारस्य ककारादेशो भवति। तर्हि किं रूपं जातं चक् से ककारात् परस्य सकारस्य आदेश प्रत्यययोः इति षत्वं कष योगे क्ष इति रूपे किं रूपं सिद्धं चक्षे। द्विवचने अथामि तेः एत्वे चक्षाथे। बहुवचने ध्वमि तेः एत्वे चक्ष द्वे। धकारे झलि परे चक्ष इत्यत्र संयोगादेः ककारस्य लोपे चष द्वे। चष इत्यत्र षकारः मूर्धन्यः तद्योगे द्वे इत्यत्र धकारस्य ष्टुत्वेन ढकारे चष द्वे षकारस्य जस्त्वेन डकारे जलां जसि षकारस्य जस्त्वं डकारः। तर्हि किं रूपं सिद्धं चड्ढ्वे। उत्तम पुरुषे एकवचने इटः इकारस्य एत्वे चक्ष ए सम्मेलने चक्षे। द्विवचने चक्षुवहे बहुवचने चक्षुमहे। अत्र तु संयोगादिलोपो नास्ति झल्पर्कत्वाभावात्। वकारः झल् नास्ति मकारः झल् नास्ति। एवं च लटि लकारे चक्ष धातोः रूपाणि जातानि चष्टे चक्षाते चक्षते चक्षे चक्षाथे चड्ढ्वे चक्षे चक्षुवहे चक्षुमहे। चक्षे इति रूपं द्वयोः स्थानयोः सिद्धं। कुत्र कुत्र मध्यम पुरुषैक वचने अपि उत्तम पुरुषैक वचने अपि। मध्यम पुरुषैक वचने तो संयोगादि ककारस्य लोपे कृते षकारस्य कत्वे ककारात् परस्य सकारस्य षत्वे कषयोगे क्ष इति रूपे जाते। उत्तम पुरुषैक वचने तो चक्ष धातुः अस्ति अग्रे इट् प्रत्ययः अस्ति इकारस्य एत्वं सम्मेलनं चक्षे इति रूपं सिद्धम्। एवं च लटि लकारे रूपाणि उक्तानि। लटि लकारे तु एकविधानि एव रूपाणि भवन्ति। अग्रे लिटि लकारे चक्ष धातोः स्थाने ख्याय आदेशः सूत्रकारेण कथितः। सूत्रम् अस्ति चक्षिणः ख्याय। सूत्रस्य अर्थः स्पष्टः। अधिकारः वर्तते आर्धधातुके इति सूत्रस्य। अधिकारसूत्रं वर्तते आर्धधातुके तत्सूत्रम् अनुवृत्तं भवति। अतः चक्षिणः ख्याय इत्यस्य अर्थः भवति आर्धधातुके प्रत्यये परतः चक्षिणः धातोः स्थाने ख्याय आदेशो भवति। वा लिटि अयम् आदेशः लिटि लकारे विकल्पेन भवति। अन्येषु आर्धधातुकेषु नित्यं भवति परन्तु लिटि विकल्पेन भवति। अत्र भाष्ये खशादिरयम् आदेशः। भाष्ये चक्षिणः ख्याय इति सूत्रे भाष्ये भगवता भाष्यकारेण उक्तं ख्याय इत्यस्य स्थाने खशाय इति आदेशो विधातव्यः। चक्षिणः खशाय एवं आदेशः करणीयः। ख्याय इत्यत्र खकारात् परः यकारः वर्तते। भाष्यकारेण यः आदेशः उक्तः तत्र खकारात् परः षकारः वर्तते। तालव्यः षकारः खशाय इति आदेशः। किंच असिद्धकाण्डे शस्य यो वा इति स्थितम्। असिद्धकाण्डे अर्थात् पूर्वत्रासिद्धम् इत्यधिकारक्षेत्रे कुत्र वर्तते पूर्वत्रासिद्धम्?
पूर्वत्रा सिद्धम इति सूत्रम कुत्र वर्तते? अष्टमाध्यायस्य द्वितीयपादस्य प्रथमं सूत्रं, ततः अग्रे त्रिपादी वर्तते। अतः त्रिपादी असिद्धा भवति शपादसप्ताध्यायीं प्रति। किंच पूर्वत्रा सिद्धम इति अधिकारः अग्रे सर्वेषु सूत्रेषु गच्छति, सर्वत्र अयम् अर्थः भवति। इदं सूत्रं स्वपूर्वं प्रति असिद्धम्। एवं च किं भवति? त्रिपाद्याम् अपि पूर्वं प्रति परम शास्त्रम् असिद्धं भवति। तो भगवता भाष्यकारेण यदुक्तं क्षिशाय आदेशः कर्तव्यः, तत्र इदमपि उक्तं शस्य यो वा। क्षिशाय इति आदेशस्य यः शकारः तस्य स्थाने विकल्पेन यकारादेशो भवति। य आदेशो भवति विकल्पेन। अयं भाष्यकारस्य इदं वचनं कुत्र वर्तते? यत्र पूर्वत्रा सिद्धम् इत्यस्य अधिकारः अस्ति, तत्रापि कुत्र? व्याख्याकृतिभिः उक्तं णत्वप्रकरणानन्तरम्। अष्टमाध्यायस्य चतुर्थे पादे आरम्भतः णत्वप्रकरणं वर्तते। रसाभ्यां नोनः समानपदे अट्कुब्बाङ् नुं व्यवायपि इत्यादि। तस्मात् णत्वप्रकरणात् अनन्तरं इदं वचनम् अस्ति। किं वचनं? शस्य यो वा। तेन किं भवति? इदं वचनं त्रिपाद्याम् अपि पूर्वं प्रति असिद्धं भवति। तेन भाष्यकृन्मतेन ख्याय इत्यपि आदेशः जातः शस्ययत्वपक्षे। यकारादेशाभावे खशाय अयमपि आदेशः। तत्र शकारे परे खकारस्य चर्त्वं भवति, खरि च ककारः, खशाय इति जायते। हित्वात् अनयोः द्वयोः अपि प्रयोगयोः परस्मैपदे अपि आत्मनेपदे अपि रूपाणि भवन्ति। ख्या धातोः अपि रूपाणि, कषा धातोः अपि रूपाणि परस्मैपदे अपि आत्मनेपदे अपि आर्धातुकेषु लकारेषु भवन्ति। अन्यथा एकमेव रूपं स्यात्। ख्या इति धातोः परस्मैपदे आत्मनेपदे च। खशाय इति आदेशे कृते शकारस्य स्थाने विकल्पेन यकारादेशे कृते इदानीं द्वौ धातु जातौ, एकः ख्या अपरः कषा। द्वयोः अपि धातुओः द्वयोरपि पदयोः प्रयोगो भवति। तेन चतुर्विधानि रूपाणि भवन्ति अनयोः। परस्मैपदे द्विविधानि, आत्मनेपदे द्विविधानि च। किंच लिटि लकारे अयम् आदेशः विकल्पेन अस्ति वालिटि इति सूत्रेण। अतः पक्षे चक्ष धातोः अपि रूपाणि भवन्ति। एवं च लिटि लकारे पञ्चविधानि रूपाणि भविष्यन्ति। तानि अग्रिमे पाठे कथयिष्यन्ते। अत्रैव भवतु पाठविरामः। ओम शान्ति शान्ति शान्ति।